ముఖ్యంగా మా నియోజకవర్గంలో కూడా ప్యాడీ ప్రొక్యూరింగ్ మీరు మంత్రి గారు చెప్పే విధంగా చెప్తున్నారు. మీకు దాని మీద డిస్కషన్ ఏమన్నా సలహాలు సూచనలు మీ ఏరియా కావాల్సినవి ఏమన్నా ఉంటే చెప్పాలి. మీరు మంత్రి గారి లాగా ముఖ్యమంత్రి గారి లాగా మాట్లాడేస్తున్నారు. అన్ని మంత్రి గారు అందుకే చెప్తున్నా. లాస్ట్ అధ్యక్ష మంత్రి గారు చెప్పారు, దాన్ని కొంచెం మేము కూడా ముఖ్యంగా మా నియోజకవర్గంలో కూడా ప్యాడీ ప్రొక్యూరింగ్ మీరు మంత్రి గారు చెప్పే విధంగా చెప్తున్నారు. మీకు దాని మీద డిస్కషన్ ఏమన్నా సలహాలు సూచనలు మీ ఏరియా కావాల్సినవి ఏమన్నా ఉంటే చెప్పాలి. మీరు మంత్రి గారి లాగా ముఖ్యమంత్రి గారి లాగా మాట్లాడేస్తున్నారు. यद्वो यद्यद्वो वयं वयं वो यद्यद्वो वयं वो वयं वयं वो वयं प्रमिनाम प्रमिनाम वयं वो वयं प्रमिनाम प्रमिनाम वयं वयं प्रमिनाम व्रतानि व्रतानि प्रमिनाम वयं वयं प्रमिनाम व्रतानि प्रमिनाम व्रतानि व्रतानि प्रमिनाम प्रमिनाम व्रतानि विदुषां विदुषां व्रतानि प्रमिनाम प्रमिनाम व्रतानि विदुषां प्रमिनामेति प्रामिनाम व्रतानि विदुषां विदुषां व्रतानि व्रतानि विदुषां देवा देवा विदुषां व्रतानि व्रतानि विदुषां देवाः विदुषां देवा देवा विदुषां विदुषां देवा अविदुष्टरासो विदुष्टरासो देवा विदुषां विदुषां देवा अविदुष्टरासः देवा अविदुष्टरासो विदुष्टरासो देवा देवा अविदुष्टरासः अविदुष्टरास इत्यविदुः तरासः अग्निष्टद्विश्वं विश्वं तदग्निरग्निष्टद्विश्वं तद्विश्वं विश्वं तद्विश्वमा विश्वं तद्विश्वमा विश्वमा विश्वं विश्वमा पृणाति पृणात्या विश्वं विश्वमा पृणाति आपृणाति पृणात्या पृणाति विद्वान् विद्वान् पृणात्या पृणाति विद्वान् पृणाति विद्वान् विद्वान् पृणाति पृणाति विद्वान् येभिर्विद्वान् पृणाति पृणाति विद्वान् येभिः विद्वान् येभिर्विद्वान् विद्वान् येभिर्देव
देवान् ऋतुभिः कल्पयाति ऋतुभिः कल्पयाति ऋतुभिः कल्पयाति ऋतुभिरित्यतोभिः कल्पयातीति कल्पयाति एव दैव तन्नः वृषभाद्रीश्वर एव दैव तन्नः फलिशैलाधिप एव दैव तन्नः भगवान् वेङ्कट एव दैव तन्नः श्रीश्रीनिवासः परदैव तन्नः श्रीश्रीनिवासः परमन्धनन्नः श्रीश्रीनिवासः कुलदैव तन्नः श्रीश्रीनिवासः परमागतिर्नः वक्त्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः नोर्दण्डे वीरलक्ष्मीः हृदयसरसिजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः मयतु विजयताम् सर्वसाम्राज्यलक्ष्मीः श्रीर्वर्चस्वमायुष्यमारोग्यमाविधात् शोभामानम् महीयते धान्यम् धनम् वशुम् बहुपुत्रलाभम् शतसंवत्सरम् दीर्घमायुः यः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलमेवावरुन्धे श्रीदेवादे पुरन्निवेद्याः क्षेमो वैरास्तस्य शीतो वातः क्षेममेवावरुन्धे शतमानम् भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति तमहमस्मामुष्यायणाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपाय ऊर्मौरसः तमहमस्मामुष्यायणाय ओजसे वीर्याय गृह्णामि अपायो मध्यतो रसः तमहमस्मामुष्यायणाय पुष्ट्यै प्रजननाय गृह्णामि अपायो यज्ञयो रसः तमहमस्मामुष्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि एष वै विभुर्नाम यज्ञः सर्वलोह वै तत्र विभु भवति यत्रैतेन यज्ञेन यजन्ते एष वै प्रभोर्नाम यज्ञः सर्वलोह वै तत्र प्रभु भवति यत्रैतेन यज्ञेन यजन्ते एष वै ऊर्जस्वान्नाम यज्ञः सर्वलोह वै तत्रोर्जस्वद्भवति यत्रैतेन यज्ञेन यजन्ते एष वै पयस्वान्नाम यज्ञः सर्वलोह वै तत्र पयस्वद्भवति यत्रैतेन यज्ञेन यजन्ते विरक्ताय स्वामि पुष्करणीतटे रमया रममाणाय वेङ्कटेशाय
Oh